श्रीविष्णुकमलाशाङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनया च्युतः इन्दिरापुण्डरीकाक्ष रामागरुडवाहनः भागवीशेषपर्यङ्को विशालाक्षीजनार्दनः ತ್ವರ್ನಾಂಗೀ ವರದೋ ದೇವಿ ದೇವ ಹರಿಂದುಮುಖೀ ಪ್ರಭು ಸುಂದರೀನರಕ್ವಂಸೀ ಲೋಕಮುರಕ ಭಿವಾರಿ ಅಂಿಕಾ ಮಧುಸೂದನ ವೈಷ್ಣವೀದೇವೀಪುತ್ರೋ ರುಕ್ಮಿಣೀಕೇಶಿಮರ್ದನ वरलक्ष्मीजगन्नाथः कीरवाणी हलायुधः निजा सत्यव्रतो गौरी सौरिः काङ्कासुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बनः शान्ता क्षमानगः जयप्रदा बलिध्वंसि वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकं మహాదేవు పరమా పుణ్య విగ్రహ రమాకుందముఖీ ముచుకుందరప్రద వేద వేద్యాబ్దిజమాతూపాకేందూలోచన పుణ్యాంగనా పుణ్యపాదో పవని పుణ్యకీర్తన विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारीसवर्णकः मानिमन्दरधरु सावित्री जन्मवर्जितः मन्त्रगोत्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्यानारायणस्य च यः परे प्रातुरुद्धाय सर्वदा विजयी भवेत् सर्वदा विजयी भवेत् श्रीर्विष्णुकमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः इन्दिरापुण्डरी काक्षा रामाकरुडवाहनः भागवीशेषपर्यङ्को विशालाक्षीजनार्दनः वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवादिः अम्बिका मधुसूदनः वैष्णवीदेवकीपुत्रो रुक्मिणीकेशिमर्दनः वरलक्ष्मीजगन्नाथः कीरवाणीहलायुधः नित्या सच्चव्रतो गौरीशौरिः कांकासुरेश्वरः नारायणी हृषी पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बनः शान्ता क्षमानगः जयप्रदा बलिध्वंसि वसुधा पुरुषोत्तमः राज्यप्रदाखिलाभारो मायाकं सविदारणः महेश्वरी महादेवो परमापुण्यविग्रहः ರಮಾಕುಂದೀ ಮುುಕುಂದರ ಪ್ರದೇದೇದಿ ಮಾತುಪೇಂದೂಲೋಚನ ಪುಣ್ಯಾಂಗನಾ ಪುಣ್ಯ ಪಾದು ಪಾವನಿ ಪುಣ್ಯಕೀರ್ತನ ವಿಶ್ವಪ್ರಿಯ ವಿಶ್ವನಾಥ್ರೂಪೀ ವಾಸವಾದನುಜ ಸರಸ್ವತಿ ಸ್ವರ್ಣಗರ್ಭೋ ಗಾಯತ್ರಿ ಗೋಪಿಗಾ ಪ್ರಿಯೂಪ್ಞೋಕ್ತ ಭಕ್ತೀಷ್ಟ ಗುರು ಸ್ತೋತ್ರಕ್ರಿಯಾ ಸ್ತೋತ್ರ ಮಾಲಿಧರು ಸೀ ಜನ್ಮವರ್ಜಿ मन्त्रगोत्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्यानारायणस्य च यः पटे प्रातुरुद्धाय सर्वदा विजयी भवेत् सर्वदा विजयी भवेत् श्रीर्विष्णुकमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनयाच्युतः इन्दिरापुण्डरीकाक्ष रामागरुडवाहनः भागवीशेषपर्यङ्को विशालाक्षीजनार्दनः स्वर्णाङ्गीवरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः भक्तप्रिया दानवादिः अम्बिका मधुसूदनः वैष्णवीदेवकी पुत्रो रुक्मिणीकेशिमर्दनः वरलक्ष्मीजगन्नाथः कीरवाणी हलायुधः नित्या सच्चव्रतो गौरीसौरिः कांकासुरेश्वरः नारायणी हृषि पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बनः शान्ता वनमालीक्षमानगः जयप्रदा बलिध्वंसि वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकं सविदारणः महेश्वरी महादेवो परमापुण्यविग्रहः रमा मुकुन्द सुमुखी मुचुकुन्दवरप्रदः वेदवेद्याब्धिजमाता सुरूपा पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः ಸರಸ್ವತಿವರ್ಣಗರ್ಭೋ ಗಾಯತ್ರಿ ಗೋಪಿಗಾ ಪ್ರಿಯೂಪೋಕ್ತ ಭಕ್ತೀಷ್ಟ ಗುರು ಸ್ತ್ರೀ ಸವರ್ಣಕ ಮಾಲಿರಧರು ಸಾವಿತ್ರೀ ಜನ್ಮವರ್ಜಿ मन्त्रगोत्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्यानारायणस्य च यः पटे प्रातुरुद्धाय सर्वदा विजयी भवेत् सर्वदा विजयी भवेत् श्रीविष्णुकमलाशार्ङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनया च्युतः इन्दिरापुण्डरीकाक्ष रामागरुडवाहनः भागवीशेषपर्यङ्को विशालाक्षीजनार्दनः ಸ್ವರ್ಣಾಂಗಿ ವರದೋ ದೇವಿ ಹರಿರಿಂದು ಮುಖಿ ಪ್ರಭು ಸುಂದರಿ ನರಕ ಧ್ವಂಸಿ ಲೋಕ ಮುರಾಂತಕ ಭಕ್ತ ಪ್ರಿಯ ದಾನವಾರಿ ಅಂಬಿಕಾ ಮಧುಸೂದನ ವೈಷ್ಣವೀ ದೇವಕಿ ಪುತ್ರೋ ರುಕ್ಮಿಣೀ ಕೇಶಿ ಮರ್ದನಃ कीरवाणी कीरवाणीहलायुधः निजा सत्यव्रतो गौरी सौरिः काङ्कासुरेश्वरः नारायणी हृषि पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णानिरीश्वरः सती पीताम्बनः शान्ता वनमालीक्षमानगः जयप्रदा वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकं మహాదేవు మహాదేవర పుణ్య విగ్రహ రమాకుందముఖీ ముచుకుందరప్రద వేద వేద్యాబ్దిమాతన పుణ్యాంగనా పుణ్యపాదో పవని పుణ్యకీర్తన विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः मानिनी मानिनीमन्दरधरु सावित्री जन्मवर्जितः मन्त्रगोत्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्ना लक्ष्म्यानारायणस्य च

श्रीविष्णुकमलाशाङ्गीलक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहुः क्षीराब्धितनया च्युतः भार्गवी रामाकरुडवासनः भार्गविशेषपर्यङ्को जनार्दनः ವರದೋ ಸ್ವರ್ಣಾಂಗೀವರದೋ ದೇವ ಹರಿಂದುಮುಖಿ ಪ್ರಭು ಸುಂದರೀನರಕ್ವಂಸೀ ಲೋಕಮುರ ಭಕ್ತಪ್ರಿಯವಾರಿ ಅಂಿಕಾ ಮಧುಸೂದನ ವೈಷ್ಣವೀದೇವೀಪುತ್ರೋ ರುಕ್ಮಿಣೀಕೇಶಿಮರ್ದನ जगन्नाधः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्तासुरेश्वरः नारायणी हृषी पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च वर्णवर्णानिरीश्वरः सती पीताम्बनः शान्ता वनमालीक्षमानगः जयप्रदा बलिध्वंसि वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकं మహేశ్వరీ పరమా పుణ్య విగ్రహ రమాకుందముఖీ ముచుకుందరప్రదవేద్యాబ్దిజమాతూపాకేందూలోచన పుణ్యాంగనా పుణ్య పాదు పవని పుణ్యకీర్తన विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिका प्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः तोत्र तोत्र सुकुमारी, स्तोत्रकारः मानिनी मानिनीमन्दरधरु सावित्री जन्मवर्जितः मन्त्रगोत्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां नारायणस्य च यः प्रातुरुद्धाय सर्वदा विजयी भवेत् सर्वदा विजयी भवेत् इति श्रीलक्ष्मीनारायणाष्टोत्तरशतनामस्तोत्रम् सम्पू